काव्यालोकं स्फुटयामि, काव्यालोकं स्पष्टीकरोमि। यः काव्यालोकः जनाय पूर्वं बोद्धुम् अशक्तप्रायं प्रायः तं काव्यालोकम् अहं स्पष्टीकरोमि स्वलोचननियोजनेन। इति कश्चन पाठः ह्यस्तने दिवसे आसीत्। हाँ, एवं आसीत् तत्र अभिनवगुप्तेन लोचनटीकायाः प्रामाण्यं ख्यापयितुं स्वगुरुः स्मृतः कि गुरोः समीपे एव गुरोः चरणार विन्दे अध्युष्य मया श्रुतं शास्त्रं हृद्यं कृतं हृदय प्रियं कृतं। इतिहासवशात् यत्र प्रतिहारेन्दुराजः साहित्यशास्त्रस्य गुरुः अभिनवगुप्तस्य इति उक्तं वर्तते। तो लोचन टीकायां प्रामाण्यम अस्ति परंपरा प्राप्तत्वात् इति प्रतिपादितम्। अग्रे वर्तते स्वेच्छाकेसरिणः स्वच्छच्छायायासितेन्दवः त्रायन्तां वो मधुरिपोः प्रपन्नार्ति छिदो नखाः। अस्य अर्थः सर्वैः ज्ञायते एव। त्रायन्तां त्रैंग पालने धातु वर्तते त्रय धातुः। तो त्रायन्ताम् इति लोट्लकारस्य बहुवचनं प्रथम पुरुषस्य वर्तते। त्रायन्तां रक्षन्तु के रक्षन्तु तर्हि कर्तृपदं वर्तते नखाः। नखाः त्रायन्ताम् वस्तुतः त्राणस्य करणानि भवन्ति नखाः। यथा बधस्य रावणबधस्य कर्णं वर्तते बाणः, किन्तु केनचित् उच्यते बाणः रावणं हन्ति। तर्हि हननक्रियायां बाणस्य स्वातन्त्र्यं बोधयितुम् अतिशयं बोधयितुं तत्र कर्तृत्वम् उच्यते कि बाणः हन्ति। तथैव अत्र वक्तव्यम् आसीत् नरसिंहः नखैः त्रायन्ताम्। तो नखैः त्रायन्ताम् इति नखस्य नखानां कर्णत्वं भवति, किन्तु कर्णं यत् भवति तत् कर्तृपरतन्त्रं भवति। कर्तृव्यापारेणैव कर्णं सक्रियं भवति। अतः अत्र नखानां पारतन्त्र्यं न स्यात् त्राणे। त्राणे नखानां परतन्त्रता नास्ति इति द्योतयितुम् आनन्दवर्धनेन नखेषु कर्तृत्वम् आरोपितम् उक्तम्। एते नखाः ये सन्ति वस्तुतः चिन्मयस्य भगवतः नरसिंहस्य नखाः सन्ति। अतः नखाः अपि वस्तुतः चेतनाः एव सन्ति। तो नखेषु त्राणाय अन्यस्य कस्यचित् कर्तुः अपेक्षा न वर्तते, अपितु नखाः एव त्राणकरणे समर्थाः सन्ति।
एवं अत्र कुन्तक दिशा यदि विचारयामः तर्हि कारक वक्रता वर्तते। कारक वक्रता तत्र भवति यत्र कारकं तत्तु अन्यत् वर्तते किन्तु तत्र अन्यत् कारकत्वम् आरोप्यते, विशेष रूपेण कर्तृत्वम् आरोप्यते। तो नखेषु अत्र कर्तृत्वम् आरोपितम्। तो नखाः एव त्राणे समर्थात्, नखाः वह युष्मान् त्रायन्ताम् युष्मान्। ये ध्वन्यालोकम व्याख्यास्यन्ति पठिष्यन्ति तान्। तो कस्य नखाः सन्ति? तो मधुरिपोः। मधोः रिपोः, मधु नामकः वर्तते कश्चन दैत्यः, यः भगवतः कर्णमलात् उद्भूतः महाशूरः। तस्य मधोः रिपुः वर्तते, हन्त्रित्वेन घातकत्वेन यः रिपुः वर्तते भगवान् विष्णुः, स मधुरिपुः। अत्र पर्याय वक्रतापि वर्तते कि विष्णोः इति न उक्तं, मधुरिपोः इति उक्तं वर्तते। अर्थात यः दुष्टान् निहत्य सर्वान् त्रायते तस्य मधुरिपोः इमे नखाः सन्ति। पुनः नखाः इति कर्तृपदं वर्तते, तस्य विशेषणं वर्तते प्रपन्नार्ति छिदः। तत्प्रपन्नानां शरणागतानां आर्तिं पीडां ये छिन्दन्ति विनाशयन्ति ते प्रपन्नार्ति छिदः नखाः। छेदन क्रियायाः कर्मत्वम् अत्र आर्तिः इति पदार्थः वर्तते, तत्र वर्तते। पीडायां छेदन क्रिया कर्तृत्वं वर्तते उक्तम्। छेदन क्रियायाः कर्मत्वं यत्र उक्तं वर्तते, छेदन क्रियायाः कर्म वर्तते आर्तिः, पीडा। तर्हि छेदनस्य कर्म भवति कश्चित् मूर्तः पदार्थः। यथा काष्ठं भवति तो काष्ठं छिनत्ति। तो छेदन क्रियायाः कर्मत्वस्य योग्यता वर्तते मूर्ते द्रव्ये, किंतु अत्र अमूर्तः यः पदार्थः वर्तते पीडा। आर्ति शब्दस्य अर्थः पीडा। तो पीडायाः छेदन क्रिया कर्तृत्वं यत्र उक्तम्, तो अत्रापि वक्रता वर्तते। अथवा आर्ति शब्देन पीडादायकत्वेन यदि लक्षणया अत्र साक्षात् हिरण्यकशिपुः एव विवक्षितः भवति, तो आर्तिः वर्तते पीडा। पीडायाः कारणं वर्तते हिरण्यकशिपुः। तो अत्र कार्य कारण भाव संबंधः अस्ति। अतः शुद्धया लक्षणया अत्र आर्ति शब्दस्य अर्थः भवति आर्तेः कारणम्। यथा आयुः घृतम्, अत्र आयुः शब्देन आयुः यत् कार्यं वर्तते, कार्यवाचकः यः शब्दः वर्तते आयुरिति शब्दः, तस्य लक्षण कारणे स्वीक्रियते आयुष्कारणं। तथैव अत्र आर्ति कारणं यत् वर्तते तो सः वर्तते हिरण्यकशिपुः। तो हिरण्यकशिपुस्तु मूर्तः, अतः कर्मत्वं तत्र संभवति। तो एवं आर्ति शब्देन उभौ अपि अर्थौ ग्रहीतुं शक्यते। एतादृशं व्याख्यानम् अग्रेपि स्फुटं भविष्यति। हाँ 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 हाँ, शुद्धा साध्यवसाना लक्षणा
अत्र आर्ति पदे स्वीकृतं अत्र प्रयोजनं किं स्वीकर्तुं शक्यते? प्रयोजनम् अत्र किं स्वीकर्तुं शक्यते? अरे हिरण्यकश्यपस्य अत्र आर्तिशब्देन प्रयोगः। हाँ तो प्रयोजनम् अत्र वर्तते, यथा आयुः घृतम् अत्र वर्तते। अत्र घृतस्य आयुः प्रति अव्यभिचरित कारणत्वं द्योत्यते यथा, तथा पीडां प्रति हिरण्यकशिपोः अव्यभिचरित कारणत्वं वर्तते। अर्थात हिरण्यकशिपुः यः वर्तते स पीडामेव करोति, पीडयति एव। तो पीडया सह यः अव्यभिचरितः नित्यः संबंधः वर्तते स वर्तते हिरण्यकशिपौ वर्तते। तो हिरण्यकशिपौ पीडायाः पीडाजनकत्वस्य अव्यभिचरितः यः संबंधः तस्य द्योतनम् अत्र भविष्यति प्रयोजनम्, कि हिरण्यकशिपो किमपि अन्यत् कार्यं न करोति, स्वार्थं पीडयति एव, पीडया सह तस्य नित्यः संबंधः एवं वक्तुं शक्यते अत्र। तर्हि गुरुजी अत्र यहाँ पे आरती छेदन प्रयोजन क्यों नहीं ले सकते? गुरुजी आरती का जो छेदन है उसको हम प्रयोजन क्यों नहीं मान सकते? किसको? जो जब हिरण्यकशिपु का विनाश होगा तो वो प्रपन्नार्थी की वो शरणागता नाम उनके लिए ही कर रहे हैं, तो प्रयोजन तो वही होना चाहिए। प्रयोजन यहाँ जो है किसका प्रयोजन, या आप किसका प्रयोजन पूछ रहे हैं? ये लक्षणा का, यह लक्षणा मानेंगे। हाँ, लक्षणा का प्रयोजन। तो आरती शब्द में लक्षणा कर रहे हैं ना, तो आरती शब्द में जब लक्षणा कर रहे हैं तो आप कह रहे हैं प्रयोजन क्या कहा है आपने? हिरण्यकशिपु का विनाश जी, जो प्रपन्नार्थी नाम आरती ये छेदंती तादृशी ते नखाः। हाँ, तो आपने कहा कि हिरण्यकशिपु का मतलब विनाश, यही प्रयोजन माने। तो वो जो प्रयोजन है, तो हिरण्यकशिपु अर्थ है आपका कहाँ से आएगा? लक्षणा से ही नहीं आएगा, आरती शब्द से। आरती शब्द में जब लक्षणा करेंगे तो हिरण्यकशिपु अर्थ लक्षणा से आ रहा है वहां पर, और जब लक्षणा से आ रहा है तो हिरण्यकशिपु शब्द का ही प्रयोग यहाँ पर कवि ने क्यों नहीं किया कि प्रपन्न शत्रुच्छिदः, प्रपन्न जो शत्रु था, प्रपन्नासुरच्छिदः, तो असुर शब्द का इन्होंने प्रयोग क्यों नहीं किया? आरती शब्द से उस असुर को क्यों बताना चाहते हैं? तो लक्षणा का जो प्रयोजन होगा, आरती शब्द में आने वाली जो लक्षणा है, उस लक्षणा का प्रयोजन यही होगा कि आरती से उसका नित्य संबंध है, वो पीड़ा देता ही है। तो पीड़कत्व धर्म जो है लक्ष्य अर्थ में प्रतीत होता है, वो प्रयोजन। जैसे आप कहते हैं कि गंगायाम घोषः, तो तट में सत्य पावनत्व रूप धर्म की प्रतीति होती है। तो यहाँ आरती शब्द से लक्ष्य अर्थ जो हुआ सो हुआ हिरण्यकशिपु रूप अर्थ। तो हिरण्यकशिपु में कोई प्रयोजन होना चाहिए कि आपने उसको शब्द से, अभिधा से नहीं कह करके लक्षणा से जो कहा, तो क्या कारण है? तो वो प्रयोजन यही है कि वो नित्य पीड़ा देने वाला है। तो लक्षणा का प्रयोजन हिरण्यकशिपु में पीड़कत्व का नित्य संबंध बताना है। और वो तो आरती शब्द का जब आप नहीं करेंगे हिरण्यकशिपु अर्थ, केवल पीड़ा ही ले लेंगे, तो पीड़ा केवल जब ले लेंगे तो व्यंग्य हो जाएगा कि अर्थात जिन्होंने वो हिरण्यकशिपु का वध किया। तो
आयुर्घृतम जो है, तो आयुर्घृतम में भी यही प्रयोजन माना जाता है। जहां शुद्धा लक्षणा कार्य कारण भाव से होती है, तो शुद्धा लक्षणा मानने पर ये होगा। हाँ, और तत्र लक्षणायामपि विवक्षा भवति। भवन्तः सर्वे जानन्ति कुन्ताः प्रविशन्ति अत्र वर्तते शुद्धा लक्षणा, कि कुंत संयुक्ताः पुरुषाः गच्छन्ति, तो शुद्धा लक्षणा वर्तते। तत्र कुंतगत तैक्ष्ण्यादि यः धर्मः तस्य बोधः लक्ष्ये भवति पुरुषे, कि पुरुषाः अपि तीक्ष्णाः सन्ति, तीक्ष्ण स्वभावाः सन्ति। किंतु यदा संयोग संबंधेन लक्षणा तत्र न आश्रियते, सादृश्य संबंधेन लक्षणा स्वीक्रियते, कि कुंताः पुरुषाः, कि ये पुरुष भाला हैं। तो कुंताः कह देने से मतलब वहां सादृश्य यदि लेते हैं कि कुंत सदृशाः, तब तो गौणी लक्षणा हो जाएगी, और गौणी लक्षणा में भी कुंतगत जो धर्म है उसकी प्रतीति होगी। तो विवक्षावशात वो लक्षणाएं होती हैं। तो उसी प्रकार यहाँ आरती शब्द से कार्य कारण भाव संबंध लेकर के यदि हम लक्षणा करेंगे, तो पीड़ादायकत्व जो है, पीड़ा कारणत्व जो है, उसका अव्यभिचार व्यंग्य होगा। और यदि गौणी लक्षणा कर लें कि ये पीड़ा ही है, तो पीड़ा का यदि आरोप वैसे करेंगे तो पीड़ा स्वरूपता की बोध होगा, कि वो तो वस्तुतः असुर कोई जीव है ही नहीं, वो पीड़ा ही है, अत्यंत अभेद बोध होता है, तो उसकी प्रतीति होगी। लेकिन उचित यहाँ पर है कि लक्षणा यदि करनी है तो ये कार्य कारण भाव वाली लक्षणा होगी, तो यही यहाँ व्यंग्य होगा, यही बात है। गुरुजी, शुद्धायाः स्थाने अपि यथा घृताभिन्नम् एव आयुः, तर्हि एतादृशं शाब्दबोधः तत्र शाब्दबोधं स्वीकुर्मः एव। कुत्र यथा आयुर्घृतम् इत्यत्र अपि घृताभिन्नम् आयुः, एतादृशं तत्र अभेदरूपेण एव शाब्दबोधं स्वीकुर्मः। तत्र तर्हि अधुना एव उक्तं अत्यंत अभेदस्य व्यङ्ग्यत्वं नैव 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 अभेदेन शाब्दबोधः न इष्यते। तत्र घृतकारणम् आयुष्कारणं घृतम् इत्यात्मकतया बोधः उपपद्यते, न अभेदेन। एवं भवतु। आयुः पदस्य केवलः यदि वाच्यार्थः गृह्यते, शक्यार्थः, तदा तु आयुरभिन्नं घृतम् इति बोधः भवति। अयं बोधः यः वर्तते स तु अभिधया वक्तुं शक्यते, किन्तु स बोधः बाधितः यत्र अस्ति तस्मादेव आयुरभिन्नं घृतम् एष बोधः न स्वीकर्तुं शक्यते बाधितत्वात्। सर्वत्र एव मुखं चन्द्रः उच्यते, तत्र चन्द्राभिन्नं मुखम, तो इति शाब्दबोधः तो भवति अभिधायामेव, किन्तु निराकाङ्क्षः शाब्दबोधः अयं नास्ति। प्रमाणान्तरेण अयं बाधितः वर्तते। तस्मादेव कारणात् चन्द्रपदस्य सदृशे लक्षणा स्वीक्रियते, तर्हि चन्द्रसदृशा भिन्नं मुखम् इति लक्षणया शाब्दबोधः वर्तते। व्यञ्जनया च चन्द्रगताः ये आह्लादकादित्वादयः धर्माः सन्ति ते तत्र प्रतीयन्ते। तो एतादृशे स्थले सर्वत्र
विषयः यः भवति स भवति विशेष्यः, विशेषणं भवति विषयी। अतः घृता भिन्नम आयुः इति बोधः न अत्र वर्तते। बोधः भविष्यति आयुरभिन्नं घृतम्, आयुषा भिन्नं घृतम् इति बोधः अभिधा प्रयोज्यः अस्ति। किंतु स लक्षणया बाधितः। लक्षणया लक्षणया आयुष्कारणं घृतं हाँ, आयुष कारणा भिन्नं घृतम्। घृतम् इति बोधः हाँ, उपपद्यते। द्वयोः प्रातिपदिकार्थयोः अभेद संबन्धः अतः आयुष कारणा भिन्नं घृतम् भिन्नं घृतम्। इति लक्षणया बोधः तत्र स्वीकरणीयः। अस्तु अस्तु। अस्तु प्रपन्नार्ति छिदः नखाः तो एतावतीम् आरतिं दत्तवान्, अस्माकं तु आरतिं न छिन्नवान्। अस्तु चिन्तयन्ति। तो प्रपन्नानां शरणागतानाम् आरतिं पीडां ये छिन्दन्ति ते प्रपन्नार्ति छिदः नखाः। तो कस्य मधुरिपोः नखाः। अत्र अन्यत् विशेषणं वर्तते तत् जानन्ति। स्वच्छ स्वच्छायायासितेन्दवः। तर्हि अत्र स्वच्छा या छाया वर्तते तया छायया कान्त्या आयासिताः, आयासं प्रापिताः मने क्लेशिताः इन्दवः जैहि ते। अत्र बहुवचनेन विग्रहः न कर्तव्यः। स्वच्छ स्वच्छायया आयासितः इंदुः। इंदुः तु वस्तुतः एक एव वर्तते, अतः इंदुः इति एक वचनेन विग्रहः कर्तव्यः। तो नखाः ये सन्ति तेषु आयासकर्तृत्वम् अत्र उच्यते कि नखाः आयासं जनयन्ति। कस्य? तो इंदोः चंद्रस्य। तो चंद्रस्य आयासः केन धर्मेण भविष्यति? तर्हि स्वच्छ कान्त्या, निर्मल कान्त्या। तो स्वच्छ छायया कान्त्या आयासितः क्लेशितः इंदुः यही ते। जिन नखों ने अपनी निर्मल कांति से चंद्रमा को थका दिया, कष्ट पहुंचा दिया, कि पहले चंद्रमा ही सोचता था कि संसार में हम सबसे रमणीय वस्तु हैं, सभी लोग सम्मान हमें ही देते हैं थे। ये अभागे 10-10 नख कहाँ से आ गए चंद्रमा। अब तो मुझे कोई भी नहीं पूछेगा, आदर से मेरी ओर नहीं देखेगा। इसलिए सोच करके बहुत कि इनकी कांति तो मुझसे अधिक है। जैसे कि कोई 10-10 प्रतिभाशाली आ जाएं एक जगह, और पहले एक प्रतिभाशाली था उसी का आदर होता था, अब 10-10 आ गए तो वो परेशान हो जाता है। अब 10 से कैसे प्रतियोगिता में हासिल करूं, तो प्रतियोगिता में विजय प्राप्त करूं। तो वैसे ही तो स्वच्छया छायया आयासिता हिंदू यही ते। और फिर उसके बाद है मधुरिपोह एते न खाशंति। तो कीदृशस्य मधुरिपोह? तो स्वेच्छा केसरिणः। स्वेच्छया जह केसरी जातः, सिंहः जातः। तो स्वेच्छया केसरी जह वर्तते। अन्ये जे केसरिणः भवन्ति, अन्ये जे सिंहा भवन्ति, तेषां सिंह शरीरं स्वकर्मोपार्जितं वर्तते। यह प्राणी यादृशं कर्म करोति तादृशम् एव शरीरं प्राप्य कर्म फलं भुङ्क्ते। अस्माकं शरीराणि यानि सन्ति स्वेच्छया गृहीतानि न सन्ति। कर्मणां फलानुसारेण अस्माभिः शरीरं लब्धं। किंतु स यः वर्तते परमात्मा भगवान स्व
कर्म बंधनेन कर्म पारतंत्रेण केसरी न जातः अपितु स्वयं सः स्वतंत्रः स्वेच्छया एव स्वातंत्र्य शक्त्या एव स केसरी यह जातः। तो स्वातंत्र्य शक्त्या तत्र केसरीत्वं वर्तते, अतः तस्मिन् केसरिणी कर्म पारतंत्र्यं नास्ति, स्वतंत्रता वर्तते, अतः तस्य एव अवयवाः सन्ति एते नखाः, अतः नखेषु अपि स्वातंत्र्यं वर्तते, अतः स्वतंत्रः कर्ता इत्यनेन कर्तृत्वं यत्र सिद्ध्यति। स्वतंत्रः कर्ता इति पाणिनिना उक्तम्। तत्र वैयाकरणे परिष्कारः कृतः नहीं। अत्र स्वतंत्र शब्दस्य अर्थः यदि चेतनः क्रियते यस्मिन् स्वातंत्र्यं भवति, अन्येच्छानधीन प्रवृत्ति मानजः भवति, स एव अर्थः यदि गृह्यते तर्हि रथः गच्छति। अत्र रथस्य कर्तृत्वं न भवितुम् अर्हति, रथस्तु जडः वर्तते। अतः प्रकृत धातु वाच्य व्यापाराश्रयत्वेन यः अर्थः विवक्षितः भवति स एव कर्ता उच्यते वैयाकरणैः। यथा पच धातुः वर्तते तो पच धातुः अनेकान् व्यापारान् कथयति। पच धातुना वाच्यः अर्थः यदि प्रज्वलनात्मकः अर्थः विवक्षितः भवति और तस्य आश्रयः वर्तते वह्निः, तर्हि वह्निः एव कर्तृत्वेन मन्यते कि वह्निः पचति, अर्थात वह्निः ज्वलति। एवं यदि पच धातोः अर्थः वर्तते तण्डुलानां धारणम् इति धारणरूपः यः अर्थः अस्ति, स एव तस्य एव आश्रयत्वेन विवक्षिता यदि स्थाली भवति पात्रं तर्हि उच्यते स्थाली पचति। तो एवं तत्र प्रकृतः वाक्ये प्रयुक्तः यः वर्तते धातुः, तेन वाच्यः यः वर्तते व्यापारः, तस्य व्यापारस्य आश्रयत्वेन विवक्षितः यः अर्थः भवति स एव उच्यते कर्ता। तो तत्कर्तृत्वं यत् वर्तते वस्तुतः तो तत् गौणं कर्तृत्वम् अस्ति व्याकरण प्रक्रिया निर्वाहाय। अतएव पाणिनिना स्वतंत्रः कर्ता इति उक्तं। स्वातन्त्र्यं तु चेतन वृत्ति धर्मः वर्तते, स्वातन्त्र्यं भगवतः शक्तिः अस्ति। अतः स्वतन्त्रस्य भगवतः ये नखाः सन्ति अवयवाः, तत्रापि अवयवावयवी भावः तु वस्तुतः कल्पितः वर्तते। यतोहि ये अवतारा भवन्ति तेषां शरीराणि चिन्मयानि भवन्ति, ज्ञानमयानि भवन्ति। अतः ज्ञान रूपत्वात् चिन्मय रूपत्वात् नखेपि वस्तुतः एतद्दृष्ट्या यदि विचारयामः तर्हि कर्तृत्वम् अस्ति। किंतु यदि साधारण जन दृष्ट्या लोक प्रसिद्धि दृष्ट्या यदि विचारयामः तर्हि उच्यते कर्तृत्वम् अत्र आरोपितं वर्तते। हाँ तो लक्षण आरोपितं वर्तते, करणत्वम् अत्र वस्तुतः अस्ति। तत् काव्यं यत् वर्तते तत् लोक स्वभावम् अनुसरति। यतोहि काव्यकारणे उक्तं वर्तते लोक काव्यशास्त्राद्यवेक्षणात्, तो लोकानां लोक व्यवहारः यः वर्तते, शास्त्र व्यवहारः यः वर्तते सः अधीयते, तस्यैव तदनुकूलम् एव वर्णनम् अत्र भवति, न तु तद् विपरीतम्। अतएव लक्षणायाः आवश्यकता जाता काव्येपि। अन्यथा तु सर्वः पदार्थः यदि भगवद्रूपत्वेन चेतनः एव स्वीक्रियते तर्हि तत् सर्वत्र स्वातन्त्र्यं वर्तते, तर्हि मुख्यार्थबाधाभावात् क्वचिदपि लक्षणायाः प्रसंगः न भवति। तो अत्र स्वेच्छा शब्देन एतदेव सूचितम्। तो अयम् अर्थः यः वर्तते
स प्रसिद्धः वर्तते। अस्माभिस्तु लोचनं प्रारम्भनीयं। तो प्रथमः लोच अग्रे ध्वन्यालोकः न विचारयिष्यते, ध्वन्यालोकस्य विचारः टीकायामेव स्वयमेव टीकाकारः करोति एव। अतः मङ्गलाचरणम् एतदासीत्, अतएव तद्विषये किञ्चित् उक्तम्। अवश्यम्। अहं पङ्क्तिं पठामि आचार्याः। अहं पङ्क्तिं पठामि, भवन्तः तत्र निर्वचनं करिष्यन्ति। इतः दर्शयामि वा? दर्शनं तु आवश्यकं नास्ति, प्रायः सर्वेषां पार्श्वे पुस्तकम् अस्ति। एतदस्ति, ममापि पार्श्वे अस्ति। अस्तु अस्तु। नमः श्रीरस्तु। स्वयं भवतां म्यूट् जातमिति मन्ये। म्यूट् अस्ति। क्षम्यताम्। श्रीरस्तु। स्वयं अव्युच्छिन्न परमेश्वर नमस्कार संपत्ति चरितार्थोपि व्याख्यात्रि श्रोतॄणाम् अभिघ्नेन अभीष्ट व्याख्याश्रवण लक्षण फल संपत्तये समुचिताशीः प्रकटनद्वारेण परमेश्वर सामुख्यं करोति ग्रंथकारः। स्वेच्छा इति वृत्तिकारः। अस्तु, वृत्तिकारः। वृत्तिकारः। वृत्तिकारः परमेश्वर सामुख्यं करोति। अत्र सामुख्य शब्दस्य अर्थः अनुकूलता, आनुकूल्यम्। आनुकूल्यम्। परमेश्वरस्य अनुकूलतां करोति, परमेश्वरः अनुकूलः भवतु, भूयात्। तो वृत्तिकारः। अत्रापि वृत्तिकारः क्वचित् शब्दः प्रयुक्तः अभिनवगुप्तेन, क्वचित् च कारिकाकारः इति प्रयुक्तः। तो एतत् शब्दद्वयम् आश्रित्य ऐतिहासिकैः विवादः आरब्धः यत् ध्वन्यालोकस्य वृत्तिकारः वर्तते अन्यः आनन्दवर्धनः, कारिकाकारः अन्यः वर्तते सहृदय नामकः कश्चित्, सहृदयः। किन्तु पश्चात् पौर्वापर्यानुसन्धानेन सिद्धान्तितं यत् वस्तुतः वृत्तिकारः एव वर्तते, कारिकाकारः द्वयोः ऐक्यं वर्तते, अभेदः अस्ति। भेदेन कथनं तु एकस्मिन्नपि संभवति कि यदा स वृत्तिं करोति तदा स एव वृत्तिकारः भवति, और यदा कारिकं करोति तदा स एव कारिकाकारः। ते एतादृशाः व्यवहाराः लोके भवन्ति। तो वृत्तिकारः एकः एव, तर्हि आनन्दवर्धनः यः वर्तते स परमेश्वरस्य सामुख्यं करोति। कथं करोति? तो समुचितासिः प्रकटनद्वारेण। समुचिता वर्तते या आशिः, आशीर्वादः। आशिष शब्दः स्त्रीलिंगः, आशिः आशिषौ आशिषः। तो समुचिता या वर्तते आशिः, आशीर्वादः, तस्य प्रकटनद्वारेण, आशीर्वाद दानद्वारा। अत्र आशिः इत्यस्य विशेषणं वर्तते समुचिता आशिः। आशीर्वादः दत्तः वर्तते नखाः त्रायन्तां, मने मधुरिपोः नखाः त्रायन्तां। तो त्राणस्य अत्र कर्ता, कर्तारः नखाः सन्ति। ये ध्वन्यालोकं पठिष्यन्ति अथवा व्याख्यास्यन्ति तेषां त्राणं यत्र विवक्षितं वह वर्तते, वह युष्मान् त्रायन्ताम्। तो किं त्राणं तस्यैव भवति यः भीतः भवति।
तर्हि किं ध्वन्यालोकस्य अध्येतारः व्याख्यातारः भीताः सन्ति यथा त्राणं यदि भीतः कश्चित् अस्ति तं प्रति यदि उच्यते कि भगवान् त्रायताम् तर्हि तु समुचिता तत्र आशीः अस्ति, किन्तु यः अभीतः शूरः तत्र आशीः दीयते सत्कामना क्रियते किन्तु तस्य कृते आशीः तत्र समुचिता सम्यक उचिता नास्ति, उचिता तु अस्ति सम्यक उचिता नास्ति। तर्हि भयस्य कारणं किं वर्तते? तो मन्ये आनन्दवर्धनेन चिन्तितं कि काव्यशास्त्रे शास्त्रीयं यत् तत्त्वं वर्तते ध्वनिनामकं तत्त्वं तत् स्वीकारे भीताः भविष्यन्ति श्रोतारः अध्येतारः, यतो हि ध्वनेः अभाववादिनः अनेके विरोधिनः विराजन्ते। तो तेभ्यः विरोधिभ्यः युष्मान् नखाः त्रायन्ताम्। तो ये ध्वनेः विरोधिनः सन्ति, ध्वनि सिद्धान्तस्य ये विरोधं कुर्वन्ति, तो विरोधी एव वर्तते वस्तुतः अत्र हिरण्यकशिपुः। तो हिरण्यकशिपुः यः वर्तते तस्य तस्मात् त्राणं भवेत् युष्माकं तदेव तु ध्वन्यालोकं प्रति भवतां प्रवृत्तिः स्यात्, अन्यथा तु विरोधिनः कथयिष्यन्ति ध्वन्यालोके किमपि नास्ति, ध्वनितत्त्वं किमपि नास्ति, एतत् सर्वं तु बकवास् वर्तते, किमपि अत्र नास्ति। अतः तादृशाः ये तादृशं यत् विरोधी दलं वर्तते हिरण्यकशिपुः तं विदार्य युष्मान् त्राणं युष्माकं त्राणं नखैः भवतु इति प्रतिपादिते। तो समुचित शब्दस्य आशिषि समुचितत्वं यद् वर्तते तत्र हेतुः वक्तुं शक्यते। शूरः एव भीतान् त्रातुं शक्नोति, अतः तथा प्रतिपादितम्। तो समुचितायाः आशिषः प्रकटनद्वारेण परमेश्वर स्वामुख्यं करोति। मुख्यं तो प्रयोजनं वर्तते परमेश्वरस्य अनुकूलता, कि ममापि अनुकूलता भवेत् परमेश्वरस्य, व्याख्यातॄणां श्रोतॄणामपि च भवेत् अनुकूलता। और अनुकूलता या भवेत् तत्र अनुकूलतायाः गर्भे वर्तते आशीर्वाददानं। यः आशीर्वादः यत्र समुचितः वर्तते, भगवतः आशिषं विना ध्वन्यालोकं प्रति प्रवृत्तिः न भविष्यति व्याख्यातॄणां श्रोतॄणाम्। मधुरिपुरपि ध्वनिवादिः वा? किम्? अत्र मधुरिपोः अपि ध्वनिवादित्वम् उक्तं वा इति? मधुरिपोः ध्वनिवादी अस्ति। मधुरिपुः कः अस्ति? मधुरिपोः अपि ध्वनिवादित्वम् उक्तं वा? तथा हिरण्यकशिपौ ध्वनिविरोधिनाम् आरोपः। हाँ हाँ हाँ, तो एतद् वक्तुं शक्यते। अस्माकं पार्टी सदस्य वर्तते। हैं? अस्माकं पार्टी मध्ये अस्ति। हाँ, तो मधुरिपोः अस्ति। तो मधुरिपो यः भवति स मधुं नाशितवान् तथैव विरोधिनं नाशयतु। तो मधुरिपोः त्राणे आवश्यकता नास्ति, यथा एकस्याः पिपीलिकायाः विनाशाय परमाणु बम प्रयोगस्य आवश्यकता नास्ति, तथैव एतादृशस्य त्राणस्य कृते मधुरिपोः आवश्यकता नास्ति। तस्य नखाः एव एतत् कर्तुं समर्थाः सन्ति। तत्समुचितत्वम् आशिषि तो वक्तव्यं कि आशिषि समुचितत्वं नाम किम्? आशीर्वादः यः समुचितः भवति
यदि कश्चित् यात्रां प्रति गच्छति तो कथयन्ति शुभास्ते सन्तु पंथ पंथानः एवं वदन्ति। यदि विद्याम् अध्येतुं कश्चित् गच्छति कश्चित् आशीषं दद्यात् धन लाभः भवतु, तो धन लाभः समुचिता आशी नास्ति तत्र प्रयोजनं वर्तते विद्या, तो विद्या लाभः भवतु एता दृक् आशीः समुचिता। अस्तु। किमर्थं परमेश्वरस्य सामुख्यं करोति तत्र तादर्थ्ये चतुर्थीं वदति। अविघ्नेन अभीष्ट व्याख्या श्रवण लक्षण फल संपत्तये। अभीष्टा जा वर्तते व्याख्या, ध्वन्यालोकस्य श्रवणम, तो अभीष्टा जा व्याख्या श्रवणम च तल्लक्षणम तत्स्वरूपम यत् फलम वर्तते तस्य फलस्य संपत्तये मने सिद्धये। परमेश्वर सामुख्यस्य फलम वर्तते, फलस्य सिद्धि वर्तते अभीष्ट व्याख्या श्रवणम, तो अभीष्टायाः व्याख्यायाः श्रवणम इति यदि अर्थः की क्रियते तत्पुरुष समासः यदि क्रियते तर्हि व्याख्यात्रीणामेव फलं सिद्ध्येत। उपरि लिखितं वर्तते व्याख्यात्री श्रोत्रीणाम्, अतः क्रमेण यथासंख्यं यत्र अन्वयः कर्तुं शक्यते तदेवास्ति कि व्याख्यात्रीणां व्याख्या रूप फल व्याख्या लक्षण फल संपत्तये और श्रोत्रीणां श्रवण लक्षण फल संपत्तये। हाँ, व्याख्याताओं को व्याख्या रूप फल सिद्ध हो जाए और श्रोताओं को सुनना चाहते हैं तो श्रवण रूप फल सिद्ध हो जाए। श्रवणे व्याख्याने च कश्चन विघ्नः न भवेत्। तो कथम फल संपत्ति स्यात्, तो अविघ्नेन। अविघ्नम विघ्नानाम अभावः, अविघ्नम अव्ययी भाव समासः, तो अविघ्नेन विघ्नाभावेन व्याख्या श्रवण फल व्याख्या श्रवण लक्षण फल संपत्ति ही स्यात् एतदर्थं सामुख्यं क्रियते व्याख्यात्रीणां श्रोत्रीणां। तो वृत्तिकारः स कीदृशः वर्तते, तो वृत्तिकारस्य विशेषणं वर्तते स्वयं अव्युच्छिन्न परमेश्वर नमस्कार संपत्ति चरितार्थः अपि। वृत्तिकारः यः वर्तते स निरन्तरं परमेश्वरस्य नमस्कारं करोति। आनंद अभिनव गुप्तः जानाति आनंदवर्धनस्य दैनिकी क्रिया का आसीत्, दैनिकः आचारः कः आसीत्। तो आनंदवर्धन विषये अभिनव गुप्तः यावत् जानाति तथा तु वयं ज्ञातुं न शक्नुमः। अतः अव्युच्छिन्न विशेषेण उत्कृष्टेन उत्कर्षेण च छिन्नः यः भवति, छिन्नः त्रुटितः, उच्छिन्नः उत्कृष्टेन छिन्नः और विशेषेण उत्कृष्टेन च उत्कर्षेण च यः छिन्नः वर्तते त्रुटितः वर्तते और न तथा अस्ति इति अव्युच्छिन्नः। तो अव्युच्छिन्नः वह यः वर्तते, तो कः अस्ति अव्युच्छिन्नः, तो नमस्कारः। परमेश्वरः यः वर्तते
तस्यापि विशेषणं यद्यपि यत्र कर्तुं शक्यते अविच्छिन्नः यः वर्तते परमेश्वरः माने नित्यः यः वर्तते परमेश्वरः तस्य नित्यस्य परमेश्वरस्य नमस्कारस्य या वर्तते संपत्तिः सिद्धिः तया चरितार्थः माने कृतार्थः अस्ति वृत्तिकारः अथवा परमेश्वर शब्देनैव नित्यता ज्ञायते कि परमेश्वरः नित्यः एव भवति तर्हि तद् विशेषणं पुनः व्यभिचाराभावात् न दातुं शक्यते अतः अव्युच्छिन्नः इति नमस्कारस्य विशेषणं स्वीकर्तव्यम् कि अव्युच्छिन्नः माने निरन्तरः यः वर्तते परमेश्वर नमस्कारः परमेश्वर नमस्कारस्य विच्छेदः मध्ये न भवति निरन्तरं यः परमेश्वरं नमस्करोति हाँ तर्हि एवं स्वयं अव्युच्छिन्नः निरन्तरः यः वर्तते परमेश्वर नमस्कारः तस्य नमस्कारस्य संपत्त्या सिद्ध्या चरितार्थः अपि वर्तते यः वर्तते वृत्तिकारः सः एवमर्थं परमेश्वर सामुख्यं करोति हाँ और यदि अव्युच्छिन्न शब्दस्य विशेषणस्यापि अव्यभिचरितस्यापि विशेषणस्य प्रयोगः भवति स्वरूप ज्ञानाय कि यदि कश्चित् दुग्धं न जानाति कदाचिदपि दुग्धं न दृष्टवान् तदा तस्मै वक्तुं शक्यते कि तस्मिन् प्रकोष्ठे गच्छ दुग्धमानय तो दुग्धं कीदृशं भवति हम न जाने तदा उच्यते श्वेतं श्वेतः द्रव पदार्थः तत्र वर्तते श्वेतं दुग्धं तत्र भवति श्वेतं तर्हि दुग्धस्य स्वरूपस्य ज्ञानाय तत्र श्वेत शब्दस्य प्रयोगः वर्तते यद्यपि श्वेत शब्दस्य व्यभिचारः दुग्धात् नास्ति तथैव परमेश्वरस्य नित्यता तु वर्तते एव किन्तु ये अज्ञाः सन्ति न जानन्ति परमेश्वरः नित्यः वर्तते परमेश्वरः अथवा ब्रह्मादिवत् सोपि विनाश माने शाली वर्तते तदर्थम अव्युच्छिन्न इति मन्यते तदा परमेश्वरस्यापि विशेषणत्वम् अत्र स्वीकर्तुं शक्यते तर्हि अर्थ भवति नित्य परमात्मा के नमस्कार की संपत्ति से सिद्धि से जो स्वयं कृतार्थ हो गए हैं वृत्तिकार तो उनको यहाँ मंगल करने से कोई प्रयोजन नहीं है क्योंकि वो कृतार्थ हैं ये मंगल करने से उनको कोई लाभ होने वाला नहीं है अपितु दूसरे के उपकार के लिए व्याख्याता और श्रोताओं के उपकार के लिए वो परमेश्वर का सामुख्य कर रहे हैं गुरुजी हाँ ग्रंथकर्ता यदि स्वयं नमस्कार संपत्त्या चरितार्थः अस्ति चेत् अत्र व्याख्यायाम् अभिनवगुप्तः लिखति करोति इति मन्ये अत्र निचः प्रयोगः अधिकः तत्र श्लाघ्यः वर्तते निचः प्रयोगः कारयति इति यतोहि वह युष्मान् त्रायन्ताम् इति मुख्यः अंशः अस्ति मुख्यः ग्रन्थांशः तं ग्रन्थांशं यदि व्याख्याति कश्चित् तर्हि करोति इति सामुख्यीकरणे आनन्दवर्धनस्य एव कर्तृत्वम् अधिकं प्रतिलक्ष्यते कदाचित् निचः प्रयोगः अधिकः तत्र साधु स्यात् कारयति इति निचः प्रयोग तो नास्ति किंतु निचः अर्थः तथा भावार्थ रूपेण वक्तुं शक्यते कि यत् कारयति हाँ तदेव कारयति इति यदि क्रियापदं स्यात् निजन्त क्रियापदं तेन अधिकं स्पष्टं स्यात् नहीं हाँ किंतु अत्र स्वयं करोति तो कारयति इत्यनेन प्रतीयते यत् स्वयं स न करोति
कारयति यथा देवदत्तः यज्ञदत्तेन पाचयति तत् पाक क्रियायां तस्य अन्वयः न स्यात् किंतु अत्र आनन्दवर्धनस्यापि अन्वयः अभिप्रेतः मंगले इष्टः हाँ सोपि तत्र सन्नपि चरितार्थः हाँ चरितार्थः सन्नपि तो पुनः पुनः भगवन्नाम ग्राह्यम चरितार्थः जातः तथापि एक करोति तो प्रयोजनं तो अन्यत् वर्तते किंतु स्वकीयम् अपि कर्तृत्वं तत्र अपेक्षितं वर्तते अस्तु अस्तु परमेश्वर सामुख्य करणे कर्तृत्वं तस्यैव वर्तते तो स्वकर्तृत्वम् अपि तत्र बोधयति अवश्यम् और स्वयं तत्र पदम दत्तम स्वयं मने आत्मना आत्मना एव जह कृतः वर्तते अव्युच्छिन्नः परमेश्वरस्य नमस्कारः अथवा अव्युच्छिन्नस्य परमेश्वरस्य नमस्कारः तस्य संपत्त्या स चरितार्थः वर्तते तो स्वयं स परमेश्वरस्य नमस्कारं करोति इति प्रतीयते अन्यथा वदन्ति न यजमाना भवन्ति कि अहं तो कार्यालयं गच्छामि भवान् मम कृते जपं करोतु परमेश्वर नमस्कारं करोतु तो एवं न आसीत् स्वयं तत्र करोति इति स्वयं पदं दत्तं कि स्वयमेव आत्मना एव अव्युच्छिन्नः यः परमेश्वर नमस्कारः तेन तस्य संपत्त्या चरितार्थः कृतार्थः अयं वृत्तिकारः व्याख्यात्रीणां श्रोत्रीणां च यविघ्नेन अभीष्टं यत् वर्तते व्याख्यालक्षणं फलं श्रवणलक्षणं च फलम् अत्र द्वन्द्वः वर्तते यतः प्रत्येकं योजनीयम् अत्र अभीष्टात् चासौ व्याख्या अभीष्ट व्याख्या पूर्वम एवं करणीयम व्याख्या च श्रवणं च तो व्याख्या श्रवणे एतद् विशेषणं भविष्यति द्वयोः तो अभीष्टे माने व्याख्या अस्ति अभीष्टा तो अभीष्टा इति स्त्रीलिंगे भविष्यति एवं च श्रवणं वर्तते नपुंसकं तर्हि अभीष्टं भविष्यति तो अभीष्टा व्याख्या अभीष्टं श्रवणं तो अत्र पदद्वयं जातम् एकं नपुंसकलिंगम् एकं स्त्रीलिंगं तत्र एक शेषः भविष्यति तर्हि नपुंसकलिंग एव भविष्यति नपुंसकम् अनपुंसकेन एकवच्चास्यान्य तरस्यां तर्हि अभीष्टे इति कुर्मः तो अभीष्टे व्याख्या श्रवणे तदनन्तरं बहुव्रीहि समासः कर्तव्यः अभीष्ट व्याख्या श्रवणे लक्षणम या लक्षणम या लक्षणे करें मने स्वरूपे हाँ यस्य तत्फलम ययोः ते अहो व्याख्यात्रि श्रोत्रिण ययोः ते अभीष्ट व्याख्या श्रवण लक्षणे ते के अन्य पदार्थों को तो फले फलम विविधम वर्तते ना फलम दोनों का अलग-अलग करना है ठीक है एकम फलम वर्तते श्रवणम तो अभीष्ट व्याख्या श्रवण लक्षणे च इमे फले अभीष्ट व्याख्या श्रवण लक्षणे फले तो अत्र पुनः कर्मधारयः समासः जातः बहुव्रीहि जातः कर्मधारयः जातः तयोः फलयोः अभीष्ट व्याख्या श्रवण लक्षण फलयोः या संपत्ति तो संपत्तये यतो हि अत्र द्वे फले विवक्षिते यतो हि द्वौ अधिकारिणो स्तः व्याख्यातारः और श्रोतारः तर्हि व्याख्या
श्रवण शब्दयोः द्वंद्व समासः, व्याख्या श्रवण शब्दयोः अभीष्ट शब्देन पुनः कर्मधारय समासः, पुनः लक्षण शब्देन बहुव्रीहि समासः, पुनः फल शब्देन कर्मधारय समासः, पुनः षष्ठी तत्पुरुष समासः। एवं वर्तते। और मध्ये वर्तते व्याख्या श्रवण, द्वंद्वस्य आदौ यः भवति तस्य प्रत्येकम् अन्वयः भवति। अतः अभीष्ट शब्दस्य प्रत्येकम् अन्वयः, अभीष्टा व्याख्या अभीष्टं लक्षणम्। और द्वंद्वस्य अन्ते वर्तते लक्षण शब्दः, तो लक्षण शब्दस्यापि व्याख्यया अन्वयः और श्रवणेन अन्वयः। तो अभीष्ट व्याख्या लक्षणम फलम और अभीष्ट श्रवण लक्षणम यत् फलम तयोः संपत्तये। तो एवं आदौ अन्ते च यत् पदं वर्तते तो द्वयोः उदाहरणं यत्र दातुं शक्यते। परवल्लिंगम द्वंद्व तत्पुरुषयोः इति आश्रित्य अपि परवल्लिंगम द्वंद्व तत्पुरुषयोः इति आश्रित्य अपि तत्र अभीष्टे इति नपुंसकं स्वीकर्तुं शक्नुमः वा? परवल्लिंगम द्वंद्व तत्पुरुषयोः, तो अभीष्ट अत्र तो द्विविधः शब्दः वर्तते न? व्याख्या श्रवणे तर्हि कीदृशे व्याख्या श्रवणे तर्हि कीदृशे व्याख्या श्रवणे तर्हि अभीष्टे व्याख्या श्रवणे अभीष्टे तर्हि साक्षादेव एतत् स्वीकर्तुं शक्नुमः न साक्षात् अथवा तत्र पुनः यद् भवता सूत्रं पूर्वं तु द्वंद्व समासः कर्तव्यः एव। द्वंद्व समासः यदि न क्रियते तर्हि द्वंद्वादिः भविष्यति न अभीष्ट शब्दः, तदैव तस्य एवं भवति। तो विग्रह यदि कर्तव्य तो अभीष्ट शब्दस्य एकशेषः अभीष्टः अभीष्टम् इत्यनयोः तत्र एकशेषः कर्तव्यः। कर्मधारयः न भवति। अभीष्टे च इमे व्याख्या श्रवणे इति न भविष्यति। तो अभीष्टे अभीष्टा अभीष्टम् इति अभीष्टे इति एकशेषः पूर्वं भवति। अभीष्टश्च अभीष्टं च इति अभीष्टे और अभीष्टे व्याख्या लक्षणे श्रवणे व्याख्या श्रवणे। तो अभीष्ट व्याख्या श्रवणे इति संपूर्णं यत् पदं जातं तत् जातं नपुंसकलिंगम् अवश्यं। लक्षण शब्दः न तो द्वंद्व समासे न वर्तते। लक्षण शब्दः तु अत्र नपुंसकलिंगः वर्तते फल शब्दस्य विशेषणत्वेन। लक्षणं च तत् फलम्। तो बहुव्रीहौ तु परवल्लिंगम किमस्ति, बहुव्रीहौ तु लिंगम विशेष्यवत् अन्य पदार्थवत् भवति। अन्य पदार्थवत् तो फलं वर्तते नपुंसकलिंगम, तस्मादेव अत्र एवं जातम्। तर्हि अद्य समुचितासिः प्रकटनम् एव भवतु। एवं तो ऐसा तो सुदीर्घा परंपरा वर्तते, यावत् भवति तावत् भवति, किंतु अक्षरात् यः शब्दः तत्र वर्तते तो शब्दात् कथम अर्थः निःसरति इति एव तत्र विचारणीयं। भावार्थस्तु सत्र टीकायां दत्तः एव वर्तते। अब समुचितासि प्रकटनद्वारेण तस्समुचिता चासौ आसीः समुचितासीः तस्याः समुचितासिसः प्रकटनं तस्समुचितासिः प्रकटनं समुचितासिः प्रकटनम् एव द्वारम्
तो प्रकटन रूपम वर्तते द्वारम, सिह प्रकटन द्वारम तेन प्रकटन द्वारेण। अत्र सः ग्रन्थसमाप्तिं नेच्छति वा? अयं नहीं, यतोहि स्वयमेव भवतु चरितार्थः भवतु, अनेके चरितार्थाः स्युः, तथापि स्वयं तु कदाचिदपि ग्रन्थम् आरभते, अतः ग्रन्थसमाप्तिमपि इच्छति एव मनसि। नाम मङ्गलस्य ग्रन्थपरिसमाप्तिं प्रति कारणता भवति इति प्रश्नः। तर्हि ग्रन्थसमाप्तिरूपफलम् अत्र न उल्लिख्यते। वो तो तत्तु अर्थतः स्वयं सिद्धम। अग्निः येन केनापि प्रकारेण स्पृश्यते दहति एव। अतः दहनम् उल्लेखितः स्यात्। तदभिलाषेन मंगलम भवतु अथवा न भवतु, मंगलम यदि अस्ति चेत् ग्रन्थपरिसमाप्तिः समाप्ति भविष्यत्येव। तर्हि अद्य एतावदेव। अस्तु, प्रणामः गुरुजी। नमामि। प्रणामः।